श्री आदित्य कवचम। श्री आदित्य कवचम एक पवित्र और प्रभावशाली स्तोत्र है जिसे महर्षि अगस्त्य द्वारा रचा गया है। यह कवच भगवान सूर्यदेव की महिमा और कृपा का वर्णन करता है। इसे आदित्य भगवान के संरक्षण और आशीर्वाद प्राप्त करने के लिए जपा जाता है। इस स्तोत्र में भगवान सूर्य की उपासना करते हुए उनसे शारीरिक, मानसिक और आध्यात्मिक सुरक्षा की प्रार्थना की गई है। श्री आदित्य कवचम हमारे चारों ओर एक दिव्य कवच का निर्माण करता है जो विपत्तियों और कष्टों से रक्षा करता है। इस कवच का पाठ करने से सभी प्रकार के रोग और मानसिक तनाव दूर होते हैं। भगवान सूर्य की कृपा से पाठक के जीवन में ऊर्जा, शक्ति और आत्मविश्वास का संचार होता है। नियमित पाठ से आत्मा का शुद्धिकरण होता है और आध्यात्मिक उन्नति प्राप्त होती है। यह कवच जीवन की कठिनाइयों, शत्रुओं और विपत्तियों से सुरक्षा प्रदान करता है। सूर्यदेव की कृपा से व्यक्ति को यश, वैभव और सफलता प्राप्त होती है। श्री आदित्य कवच के नियमित उपासना से व्यक्ति उच्च पद और समाज में प्रतिष्ठा प्राप्त करता है। आदित्य कवच का नियमित पाठ प्रातः काल में सूर्यदेव के समक्ष करना अत्यंत शुभ माना जाता है। इसे श्रद्धा और भक्ति से करने पर न केवल सांसारिक सुख सुविधाएं मिलती है बल्कि आत्मिक शांति और मोक्ष का मार्ग भी प्रशस्त होता है। अस्य श्रीमदादित्य कवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगति छन्दसि गृणीरीति बीजं सूर्य इति शक्तिः आदित्य इति किलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयम् तुष्टाव परया भक्त्या वालखिल्यादिविर्वृतं देवासुरस्य दावन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा गृणीपातु शिरोदेशं सूर्यफालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानु अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कण्ठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्कर पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताशो नाभिं पातु नभोमनिः द्वादशात्मा कटिं पातु सविता पातु सृक्किनी उरो पातु सुरश्रेष्ठो जानुने पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु तुषाम्पतिः पादो बन्धन सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन नारायण जगत्पते अयातयामं तं कश्चिद् वेदरूपप्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिविवृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। स सत्त्वप्रधानशुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋग्वादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। इति स्कान्दपुराणे गौरीखण्डे आदित्यकवचं समाप्तम्।